बुद्धियुक्तो जहातीह उभे सुकृतदुष्कृते। तस्माद्योगाय युज्यस्व योगः कर्मसु कौशलम्। बुद्धियुक्तः जहाति इह उभे सुकृतदुष्कृते। तस्मात् योगाय युज्यस्व योगः कर्मसु कौशलम्। बुद्धियुक्तो जहातीह। बुद्धियुक्तो जहातीह। उभे सुकृतदुष्कृते। उभे सुकृतदुष्कृते। तस्माद्योगाय युज्यस्व। तस्माद्योगाय युज्यस्व। योगः कर्मसु कौशलम्। योगः कर्मसु कौशलम्। बुद्धियुक्तो जहातीह उभे सुकृतदुष्कृते। बुद्धियुक्तो जहातीह उभे सुकृतदुष्कृते। तस्माद्योगाय युज्यस्व योगः कर्मसु कौशलम्। तस्माद्योगाय युज्यस्व योगः कर्मसु कौशलम्। बुद्धियुक्तो जहातीह उभे सुकृतदुष्कृते। तस्माद्योगाय युज्यस्व योगः कर्मसु कौशलम्। बुद्धियुक्तो जहातीह उभे सुकृतदुष्कृते। तस्माद्योगाय युज्यस्व योगः कर्मसु कौशलम्।